Arjuna pleaded, "Tell me again, I pray, about the fullness of thy power and thy glory. For I feel that I am never satisfied when I listen to thy immortal words." विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ते मे मृतम्। Whatever is glorious, excellent, beautiful and mighty, be assured that it comes from a fragment of my splendor. नाम वासुदेवोऽस्मि पांडवानां धनंजयः मुनीनामप्यहं व्यासः कवीनामुशना कविः। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वम् श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजांशसंभवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। इफ दाउ थिंकेस्ट देन इट कैन बी मेड पॉसिबल। If thou thinkest that it can be made possible for me to see it, show me, show me, show me, O Lord of Lords, thine own eternal self. Bhavapyayau hi bhutanam shrutau vistarasho maya twatta कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरम् पुरुषोत्तम
मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वरते